मे तथा संग्रामे संकटे चैव विघ्नं तस्य न जायते। शुक्लांबरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः। हृदयस्थो जनार्दनः शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णु भवभयहरणं सर्वलोकैकनाथम। जय हो भगवान नारायण। ओम हरि ओम तत्सत। चलिए शुरू। आज सत्यनारायण भगवान की कथा शरद पूर्णिमा के अवसर पर सभी लोगों को सुनना चाहिए, इसलिए कि चंद्रमा पर ग्रहण लगने वाला है। ऐसे भी हर एक पूर्णिमा के दिन सत्यनारायण व्रत कथा का श्रवण करना सांसारिक ताप से मुक्त करने का अच्छा साधन है। इसलिए इसको शुरू करते हैं। पहले सत्यनारायण भगवान की कथा कहने से पहले मंगलाचरण का पाठ किया जाता है। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवी सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अमोघं पुण्डरीकाक्षं नृसिंहं दैत्यसूदनं ऋषिकेशं जगन्नाथं वागीशं वरदायकम् गुणत्रयं गुणातीतं गोविन्दं गरुडध्वजं जनार्दनं जनातीतं जानकीवल्लभं हरिं प्रणमामि सदा भक्त्या नारायणमतः परं दुर्गमे विषमे घोरे शत्रुभिः परिपीडिते निस्तारयस्व सर्वेषु यथा अग्निभयेषु च नामान्येतानि संकृत्य ईप्सितं फलमाप्नुयात्। सत्यनारायणं देवं वन्देऽहं कामदं प्रभुम् लीलया विततं विश्वं येन तस्मै नमो नमः। नीलाम्बुजश्यामलकोमलाङ्गं सीतासमारोपितवामभागं पाणौ महासायकचारुचापं नमामि रामं रघुवंशनाथं। सीतारामगुणग्राम्य
पुण्यारण्यविहारिणौ वन्दे विशुद्धविज्ञानौ कवीश्वर कपीश्वरौ श्रीराघवं दशरथात्मजमप्रमेयं सीतापतिं रघुकुलान्वयरत्नदीपम् आजानुबाहुमरविन्ददलाक्षयाक्षं रामं निशाचरविनाशकरं नमामि। ध्येयः सदा सविस्तृतमण्डलमध्यवर्ती नारायणः सरसिजासनसन्निविष्टः केयूरवान् किरीटी हारी हिरण्मयवपुधृतशङ्खचक्रः आपद्घनध्वान्तः सहस्रभानवः समिहितार्थार्पणकामधेनवः अपार संसारसमुद्रसेतवः पुनन्तु मां ब्राह्मणपादपांसवः तत्रैव गंगा यमुना च तत्र गोदावरी सिंधु सरस्वती च सर्वाणि तीर्थानि वसन्ति तत्र यत्राच्युतोदारकथा प्रसंगः। बोलिए सत्यनारायण भगवान की जय। व्यास उवाच प्रथमोऽध्यायः एकदा नैमिषारण्ये ऋषयः शौनकादयः प्रपक्षुर्मुनयः सर्वे सुतं पौराणिकं खलु। ऋषय ऊचुः व्रतेन तपसा किं वा प्राप्यते वाञ्छितं फलं तत्सर्वं श्रोतुमीक्षामः कथयस्व महामुने। सूत उवाच नारदेनैव सम्पृष्टो भगवान् कमलापतिः सुरर्षये यथैवाह तच्छृणुष्व समाहिताः। एकदा नारदो योगी परानुग्रहकाङ्क्षया पर्यटन् विविधान् लोकान् मृत्युलोकमुपागतः। ततो दृष्ट्वा जनान् सर्वान् नानाक्लेशसमन्वितान् नानायोनिसमुत्पन्नान् क्लिश्यन्मानान् सर्वकर्मभिः केनोपायन चैतेषां दुःखनाशो भवेत् ध्रुवम् इति सञ्चित्य मनसा विष्णुलोकं गतस्तदा। तत्र नारायणं देवं शुक्लवर्णं चतुर्भुजं शंखचक्र गदा पद्मवनमाला विभूषितं दृष्ट्वा तं देवदेवेशं स्तोतुमसमुपचक्रमे। नारद उवाच नमो वाङ्मनसातीतरूपायानन्तशक्तये आदिमध्यान्तहीनाय निर्गुणाय गुणात्मने सर्वेषामादिभूताय भक्तानामार्तिनाशिने। श्रुत्वा स्तोत्रं ततो विष्णु नारदं प्रत्यभाषत। श्रीभगवान् उवाच किमर्थमागसोति त्वं किं ते मनसि वर्तते कथयस्व महाभाग तत्सर्वं कथयामि ते। नारद उवाच मर्त्यलोके जना सर्वे नानाक्लेशसमन्विता नानायोनिसमुत्पन्नाः पच्यन्ते पापकर्मभिः। तत्कथं समयेनाथ लघुपायेन तद्वद श्रोतुमीच्छामि तत्सर्वं कृपास्ति यदि ते मयि। श्रीभगवान् उवाच साधु पृष्ठं त्वया वत्स लोकानुग्रहकाङ्क्षया यत्कृत्वा मुच्यते मोहात् तच्छृणुष्व वदामि ते। व्रतमस्ति महत्पुण्यं स्वर्गे मर्त्ये च दुर्लभं तव स्नेहान्मया विप्रकाशः क्रियते धुना। सत्यनारायणस्यैव व्रतं सम्यग् विधानतः कृत्वा सद्यः सुखं भुक्त्वा परत्र च मोक्षमाप्नुयात्। तच्छ्रुत्वा भगवद्वाक्यं नारदो पुनरब्रवीत्। नारद उवाच किं फलं किं विधानं च कृतं चेकेनैव तद्व्रतं तत्सर्वं विस्तरात् ब्रूहि कदा कार्यं व्रतं प्रभो। श्रीभगवान् उवाच
दुःखशोकादिसम्मन्नं धनधान्यप्रवर्धनं सौभाग्यसन्ततिकरं सर्वत्र विजयप्रदम् यस्मिन् कस्मिन् दिने मर्त्यो भक्तिश्रद्धासमन्वितः सत्यनारायणं देवं यजे चैव निशामुखे तोरणादि च कर्तव्यं कदलीस्तम्भमण्डितं पञ्चभिः कलशैर्युक्तं ध्वजाश्चैव समन्वितम् जलपूर्णं सरत्ने च पूगीफलसमन्विते भूषिते पुष्पमालाभिः सप्तधान्योपरि स्थिते छादयेत् पष्टवस्त्रैः नानावस्त्रविचित्रतैः चन्दनादिसुगन्धेन लेपयेत् गृहमण्डपम् शङ्खभैरी मृदङ्गं च वादयेत् बहुभिर्जनैः नानामङ्गलचारस्तु कर्तव्यं निजसज्जनैः सन्ध्यायां नियमं कृत्वा दन्तधावनपूर्वकं प्रातरुत्थाय मेधावी स्नात्वा आवश्यकमाचरेत् तदनु प्रतिमामेकां सुवर्णस्य शुभाकृतिं कारयेत् पवितमानेन स्थापयेत् यथाविधिः पञ्चामृतस्ततो वस्त्रयुग्मेन परिवेष्टितां ताम्रपात्रे सुविन्यस्य स्थापयेत् प्रतिमां शुभां प्रतिष्ठां च प्रकुर्वीत स्वस्तिवाचनपूर्वकम् चन्दनेन सुगन्धेन पुष्पैकालोद्भवैः फलैः धूपदीपैश्च नैवेद्यैस्ताम्बूलैः सफलैः शुभैः ब्राह्मणैर्बान्धवश्चैव सहितो धर्मतत्परः नैवेद्यं भक्तितो दद्यात् सपादं भक्ष्यमुत्तमम् रम्भाफलं घृतं क्षीरं गोधूमस्य च चूर्णकम् अभावे शालिचूर्णं वा शर्करा च गुडं तथा सपादं सर्वभक्ष्याणि चैत्कृत्य निवेदयेत् विप्राय दक्षिणां दद्यात् कथां श्रुत्वा जनैः सह ततश्च बन्धुभिः सार्धं विप्रांश्च प्रतिभोजयेत् प्रसादं भक्षयेत् भक्त्या नित्यगीतं गीतादिकं चरेत् ततश्च स्वगृहं गच्छेत् सत्यनारायणमस्मरम् एवं कृते मनुष्याणां वाञ्छितसिद्धिः भवेत् ध्रुवम् विशेषतः कलियुगे लघुपायोस्ति भूतले बोलिए श्री वृंदा बिहारी लाल की जय। सत्यनारायण व्रत कथायां प्रथमो अध्यायः। द्वितीयोऽध्यायः सूत उवाच यथान्यत् सम्प्रवक्ष्यामि कृतं येन पुरा द्विज काश्चित् काशीपुरे रम्ये यासि द्विप्रोति निर्धनः क्षुत्रिङ्ग्याभ्यां व्याकुलो भूत्वा नित्यं बभ्राम भूतले दुःखितं ब्राह्मणं दृष्ट्वा भगवान् ब्राह्मणप्रियः वृद्धब्राह्मणरूपस्तं प्रपक्ष द्विजमादरात् किमर्थं भ्रमसे विप्रमहि नित्यं सुदुःखितः तत्सर्वं श्रोतुमिच्छामि कथ्यतां द्विजसत्तम। ब्राह्मण उवाच ब्राह्मणोऽति दरिद्रोऽहं भिक्षार्थं वै भ्रमे महिम् उपायं यदि जानासि कृपया कथय प्रभो। वृद्धब्राह्मण उवाच सत्यनारायणो विष्णुर्वाञ्छितार्थफलप्रदः तस्य त्वं पूजनं विप्रं कुरुष्व व्रतमुत्तमम् यत्कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः। विधानं च व्रतस्यापि विप्राया भाष्ययत्नतः सत्यनारायणो वृद्धस्तत्रैवान्तरधीयत तद्व्रतं संकरिष्यामि यदुक्तं ब्राह्मणेन वै इति सञ्चित्य विप्रोऽसौ रात्रौ निद्रा न लब्धवान्। ततः प्रातः समुत्थाय सत्यनारायणव्रतं करिष्ये इति संकल्प्य भिक्षार्थम् अगमद्विजः। तस्मिन्नेव दिने विप्रः प्रचुरं द्रव्यमाप्तवान् तेनैव बन्धुभिः सार्धं सत्यस्य व्रतमाचरत्।
सर्वदुःख विनिर्मुक्तः सर्वसम्पत्समन्वितः बभूव स्वद्विजश्रेष्ठो व्रतस्यास्या प्रभावतः। ततः प्रभृति कालं च मासि मासि व्रतं कृतम् एवं नारायणस्येदं व्रतं कृत्वा द्विजोत्तमः सर्वपाप विनिर्मुक्तो दुर्लभं मोक्षमाप्तवान् व्रतमस्य यदा विप्राः पृथिव्यां संचरिष्यति तदैव सर्वदुःखं च मनुष्यस्य विनश्यति एवं नारायणेनोक्तं नारदाय महात्मने मया तत्कथितं विप्राः किमन्यत् कथयामि ते ऋषयौचुः तस्माद् विप्रां श्रुतं केन पृथिव्यां चरितं मुने तत्सर्वं श्रोतुमिच्छामः श्रद्धास्माकं प्रजायते। श्रुत उवाच शृणुध्वं मुनयः सर्वे व्रतं येन कृतं भुवि एकदा स्वद्विजवरो यथा विभव विस्तरैः बन्धुभिः स्वजनैः सार्धं व्रतं कर्तुं समुद्यतः एतस्मिन्नन्तरे काले काष्ठक्रेता समागमत् बहिः काष्ठं च संस्थाप्य विप्रस्य गृहमाययौ तृष्णाया पीडितात्मा च दृष्ट्वा विप्रं कृतं व्रतं प्रणिपत्य द्विजं प्राह किमिदं क्रियते त्वया कृतेन किफलमाप्नोति विस्तराद वद मे प्रभो। विप्र उवाच सत्यनारायणस्येदं व्रतं सप्रेप्सितप्रदं तस्य प्रसादान्मे सर्वं धनधान्यादिकं महत् तस्मादेतत्व्रतं कृत्वा ज्ञात्वा काष्ठक्रेतातिहर्षितः पपौ जलं प्रसादं च भुक्त्वा स नगरं जयौ सत्यनारायणं देवं मनसा इत्यचिन्तयत् काष्ठं विक्रयतु ग्रामे प्राप्यते चाचयद्धनं तेनैव सत्यदेवस्य करिष्ये व्रतमुत्तमम् इति सञ्चित्य मनसा काष्ठं कृत्वा तु मस्तके जगाम नगरे रम्ये धनीनां यत्र संस्थितिः तद्दिने काष्ठमूल्यं च द्विगुणं प्राप्तवान् असौ ततः प्रसन्नहृदयः सुपक्वं कदलीफलं शर्कराघृतदुग्धं च गोधूमस्य च चूर्णकम् कृत्वैकत्र सपादं च गृहीत्वा स्वगृहं जयौ ततो बन्धून् समाहूय चकार विधिना व्रतम् तद्व्रतस्य प्रभावेण धनपुत्रान्वितो भवति इह लोके सुखं भोक्त्वा चान्ते सत्यपुरं जयौ। बोलिए श्री वनवृंदा बिहारी लाल की जय। बोलिए सत्यनारायण भगवान की जय। तृतीयोऽध्यायः सूत उवाच पुनरग्रे प्रवक्ष्यामि शृणुध्वं मुनिषत्तमाः पुरा चोल्कामुखो नाम नृपश्चासीन्महामतिः जितेन्द्रियः सत्यवादी ययौ देवालयं प्रति दीने दीने धनं दत्त्वा द्विजान् सन्तोषयत्सुधिः भार्या तस्य प्रमुग्धा च सरोजवदना सती भद्रशीला नदीतीरे सत्यस्य व्रतमाचरत् एतस्मिन्नन्तरे तत्र साधुरेकः समागतः वाणिज्यार्थं बहुधनैः अनेकैः परिवारितः नावं संस्थाप्य तत्तीरे जगाम नृपतिं प्रति दृष्ट्वा सव्रतिनं भूपं प्रपक्ष विनयान्वितः साधुरुवाच किमिदं कुरुषे राजन् भक्तियुक्तेन चेतसा प्रकाशं कुरु तत्सर्वं श्रोतुमिच्छामि साम्प्रतं। राजोवाच पूजनं क्रियते साधोर्विष्णुरतुलतेजसः व्रतं च स्वजनैः सार्धं पुत्रवाद्यातिकां तया भूपस्य वचनं श्रुत्वा साधुः प्रोवाच सादरं सर्वकथय मे राजन् करिष्येऽहं प्रबोधितम् ममापि सन्ततिर्नास्ति ह्येतस्माञ्जायते ध्रुवं ततो निर्वीत्य वाणिज्यात् सानन्दो गृहमागतः भार्यायै कथितं सर्वं व्रतं सन्ततिदायकं तदा व्रतं करिष्यामि यदा मे सन्ततिर्भवेत्
इति लीलावक्विप्राह पत्नीं साधुं च सत्तमः एकस्मिन् दिवसे तस्य भार्या लीलावती सती भक्तियुक्ता आनन्दचिता भगवधर्मपरायणा गर्भिणी सा भवत् तस्य भार्या सत्यप्रसादतः दशमे मासि वै तस्या कन्या रत्नमजायत दिने दिने सा ववृधे शुक्लपक्षे यथा शशि नाम्ना कलावती चेति तन्नामकरणं कृतं ततो लीलावती प्राह स्वामिनं मधुरं वच न करोषि किमर्थं वै पुरा संकल्पितं व्रतम् साधुर्वाच विवाहसमये स्वस्या करिष्यामि व्रतं प्रिये इति भार्या समाश्वास्य जगाम नगरं प्रति ततः कलावती कन्या ववृधे पितृवेश्मनि दृष्ट्वा कन्यां ततः साधु नगरे सखिभिः सह मन्त्रयित्वा दूतं प्रेषयामास धर्मवित् विवाहार्थं च कन्यायां वरं श्रेष्ठं विचारय तेनाज्ञप्तदूतोऽसौ काञ्चनं नगरं ययौ तस्मादेकं वणिक्पुत्रं समादाय गतो हि सः दृष्ट्वा तु सुन्दरं बालं वणिक्पुत्रं गुणान्वितं ज्ञातिभिर्बन्धुभिः सार्धं परितुष्टेन चेतसा दत्तवान् साधुः पुत्राय कन्यां विधिविधानतः ततो भाग्यवशातेन विस्मृतं व्रतमुत्तमं विवाहसमये तस्यास्तेन रुष्टो भवत्प्रभुः ततः कालेन नियतो निजकर्म विशारदः वाणिज्यार्थं ततः शीघ्रं जामातृसहितो वणिरत्नसारपुरे रम्ये गत्वा सिन्धुसमीपतः वाणिज्यमकरोत् साधुर्जामात्रा श्रीमता सह तौ गतौ नगरे रम्ये चन्द्रकेतौ नृपस्य च एतस्मिन्नेव काले तु सत्यनारायणप्रभुः भ्रष्टप्रतिज्ञमालोक्यं शापं तस्मै प्रदत्तवान् दारुणं कठिनं चास्य महद्दुःखं भविष्यति एकस्मिन् दिवसे राज्ञो धनमादाय तस्करः तत्रैव चागतश्चोरौ वणिजौ तत्र संस्थितौ तत्पश्चाद्धावकान् दूतान् दृष्ट्वा भीतेन चेतसा धनं संस्थाप्य तत्रैव स तु शीघ्रमलक्षितः ततो दूताः समायाता यत्रास्ते सज्जनो वणिक् दृष्ट्वा नृपधनं तत्र बद्ध्वा नीतौ वणिक्सुतौ हर्षेण धावमानाश्च ऊचु नृप समीपतः तस्करौ द्वौ समानीतौ विलोक्य ज्ञापय प्रभो राज्ञा ज्ञप्तस्ततः शीघ्रं दृढं बद्ध्वा तु तावुभौ स्थापितौ तौ महादुर्गे कारागारे विचारतः मायया सत्यदेवस्य न श्रुतं कैस्तयोर्वचः अतस्तयोर्धनं ज्ञात्वा गृहीतं चन्द्रकेतुना तश्चापाश्च तयोर्गेहे भार्या चैवाति दुःखिता चौरेणापहृतं सर्वं गृहे यश्च स्थितं धनम् आधिव्याधिसमायुक्ता क्षुत्पिपासाति दुःखिता यन्नचिन्ता परा भूत्वा बभ्राम च गृहे गृहे एकस्मिन् दिवसे जाता क्षुधार्ता द्विजमन्दिरं गत्वा पश्यद्व्रतं तत्र सत्यनारायणस्य च उपविश्य कथां श्रुत्वा वरं प्रार्थितवत्यपि प्रसादभक्षणं कृत्वा यरौ रात्रौ गृहं प्रति माता कलावती कन्यां कथयामास प्रेमतः पुत्री रात्रौ स्थिता कुत्र किन्ते मनसि वर्तते। कन्या कलावती प्राह मातरं प्रति सत्वरं द्विजालये व्रतं माता दृष्टं वाञ्छित सिद्धिदं तच्छ्रुत्वा कन्यका वाक्यं व्रतं कर्तुं समुद्यता या मुदा तु वणिक्भार्या सत्यनारायणस्य च व्रतं चक्रे सैव साध्वी बन्धुभिः स्वजनैः सह भर्तृजा मातरौ क्षिप्रमागच्छेतां श्रमाश्रमम् अपराधं च मे भर्तु जामातुः क्षन्तुमर्हसि
व्रतेनानेन तुष्टौषौ सत्यनारायणः पुनः दर्शयामास स्वप्नं हि चन्द्रकेतुं नृपोत्तमं वन्दितौ मोचयत् प्रातर्वाणिजौ नृपसत्तम देयं धनं च तत्सर्वं गृहीतं यत्त्वयाधुना नो चेत् त्वां नाशयिष्यामि स्वराज्यधनपुत्रकम् एवमाभास्य राजानं ध्यानगम्यो भवत्प्रभुः ततः प्रभातसमये राजा स्वस्वजनैः सह उपविश्य सभामध्ये प्राह स्वप्नं व्रणं प्रति बद्धौ महाजनौ शीघ्रं मोचयौ द्वौ वणिक्सुतौ इति राज्ञो वचः श्रुत्वा मोचयित्वा महाजनौ समानीय नृपस्याग्रे प्राहुस्ते विनयान्विता यानितौ द्वौ वणिक्पुत्रो मुक्तो निकटबन्धना ततो महाजनौ नत्वा चन्द्रकेतुं नृपोत्तमम् स्मरन्तौ पूर्वविरतान्तं नोचतु भयविह्वलौ राजा वणिक्सुतौ वीक्ष्य वचः प्रोवाच सादरं दैवात् प्राप्तं महदुःखम् इदानीं नास्ति वै भयम् तदा निगडसन्त्यागं क्षौरकर्माद्यकारयत् वस्त्रालङ्कारकं दत्त्वा परितोष्य नृपश्यतौ पुरस्कृत्य वणिक्पुत्रो वचसा तोषयद्वृशं पुरानीतं तु तद्द्रव्यं द्विगुणीकृत्य दत्तवान् प्रोवाच ततो राजा गच्छ साधो निजाश्रमं राजानं प्रणिपत्याह गन्तव्यं त्वत्प्रसादतः बोलिए श्रीमन वृंदा विहारी लाल की जय सत्यनारायण भगवान की जय। चतुर्थोऽध्यायः। यात्रां तु कृतवान् साधुर्मङ्गलाचारपूर्विकं ब्राह्मणाय धनं दत्त्वा तदा तु नगरं ययौ कियद्दूरे गते साधौ सत्यनारायणः प्रभु जिज्ञासां कृतवान् साधो किमस्ति तव नौस्थितं ततो महाजनौ मत्तो हेलया च प्रहर्ष वै कथं पृच्छसि भो दण्डीन् मुद्रा नेतुं किमक्षसि लतापत्रादिकं चैव वर्तते तरणौ मम निष्ठुरं च वचः श्रुत्वा सत्यं भवतु ते वचः। एवमुक्तो गतः शीघ्रं दण्डितस्य समीपतः कियद्दूरे ततो गत्वा स्थितः सिन्धुसमीपतः गते दण्डिनि साधुश्च कीर्तनित्यक्रियास्तदा उत्थितां तरणीं दृष्ट्वा विस्मयं परमं ययौ दृष्ट्वा लतादिकं चैव मूर्छितो न्यत्पतद्भुवि लब्धसंज्ञो वणिक्पुत्रः ततश्चेष्टात्मिनो चिन्तान्वितोऽभवत् तदा तु दुहितुः कान्तौ वचनं चेदमब्रवीत् किमर्थं क्रियते शोकः शापो दत्तश्च दण्डिना शक्यते तेन सर्वं हि कर्तुं चात्र न संशयः तच्छरणं यामो वाञ्छितार्थो भविष्यति जामातुर्वचनं श्रुत्वा तत्सगास्तं तगदगतस्तदा स दृष्ट्वा च दण्डिनं भोक्त्या नत्वा प्रोवाच सादरं क्षमस्वं चापराधं मे यदुक्तं नवसन्निधौ एवं पुनः पुनर्नत्वा महाशोकाकुलो भवत् प्रोवाच वचनं दण्डी विलपन्तं विलोक्य च मारुदिः शृणु मद्वाक्यं मम पूजा बहिर्मुखः ममाज्ञया च दुर्बुधे लब्धं दुःखं मुहुर्मुहुर् तच्छ्रुत्वा भगवद्वाक्यं स्तोतुं कर्तुं समुद्यतः साधुर्वाच त्वन्माया मोहिता सर्वे ब्रह्माद्यास्त्रिदिवौकसः न जानन्ति गुणं रूपां तवाश्चर्यमिदं प्रभो बूढोऽहं त्वां कथं जाने मोहितस्तस्वमायया प्रसीद पूजयिष्यामि यथा विभव विस्तरैः पुरावीतं च तत्सर्वं त्राहि मां शरणागतं श्रुत्वा भक्तियुतं वाक्यं परितुष्टो जनार्दनः वरं च वाञ्छितं दत्त्वा तत्रैवान्तर्दधे हरे ततो नावं समारुह्य दृष्ट्वा भीतप्रपूरितां कृपया सत्यदेवस्य सफलं वाञ्छितं मम इत्युक्त्वा स्वजनैः सार्धं पूजां कृत्वा यथाविधि हर्षेण चाभवत्पूर्णः सत्यदेव प्रसादतः नावं संयोज्य यत्नेन स्वदेशगमनं कृतं
साधुर्जा मातरं प्राह पश्य रत्नपुरीं मम दूतं च प्रेषयामास निजवीतस्य रक्षकं दूतौषौ नगरं गत्वा साधु भार्या विलोक्य च प्रोवाच वाञ्छितं वाक्यं न त्वां बन्धाञ्जलिस्तदा निकटे नगरस्यैव जामात्रा सहितो वणिक् आगतो बन्धुवर्गैश्च वीतैश्च बहुभिर्युतः श्रुत्वा दुःखद्मुखद्वाक्यं महाहर्षवती सती सद्यपूजां ततः कृत्वा प्रोवाच तनुजां प्रति व्रजामि शीघ्रमागच्छ साधु सन्दर्शनाय च इति मातृवचः श्रुत्वा व्रतं कृत्वा समाप्य च प्रसादं च परित्यज्य गता सापि पतिं प्रति तेन रुष्टः सत्यदेवो भर्तारं तरणीं तथा संहृत्य च धनैः साधो जले तस्याममञ्जय ततः कलावती कन्या न विलोक्य निजं पतिं शोकेन महता तत्र रुदन्ती चापतद्भुवि दृष्ट्वा तथाविधां नावं कन्यां च बहुदुःखितां भीतेन मनसा साधुः किमाश्चर्यमिदं भवेत् चिन्त्यमानाश्च ते सर्वे बभूवस्तरिका तरिवाहकाः ततो लीलावती कन्या दृष्ट्वा सा विह्वलाभवत् विललापाति दुःखेन भर्तारं चेदमब्रवीत् इदानीं नौकया सार्धं कथं सोऽभूदलक्षितः न जाने कस्य देवस्य हेलया चैव साहृता सत्यदेवमासमाहात्म्यं ज्ञातुं वाकेन शक्यते इत्युक्त्वा विललापैवं ततश्च स्वजनैः सह ततो लीलावती कन्या क्रोडे कृत्वा रुरोधः ततः कलावती कन्या नष्टे स्वामिनि दुःखिता गृहीत्वा पादुकां तस्याननुगन्तुं च मनो दधे कन्ययास्य ऋतं दृष्ट्वा सौभार्यः सज्जनो वणिक् अतिशोकेन सन्तप्तः चिन्तयामास धर्मवित् हृतं वा सत्यदेवेन भ्रान्तोऽहं सत्यमायया सत्यपूजां करिष्यामि यथा विभवविस्तरैः इति सर्वान् समाहूय कथयित्वा मनोरथं नत्वा च दण्डवद्भूमौ सत्यदेवं पुनः पुनः ततस्तुष्टः सत्यदेवो दीनानां परिपालकः जगादवचनं चैव कृपया भक्तवत्सलः त्यक्त्वा प्रसादं तं कन्यापतिं द्रष्टुं समागता यतो दृष्टो भवतस्या कन्यकाया पतिध्रुवं गृहं गत्वा प्रसादं च भुक्त्वा सायाति चेत् पुनः लब्धभर्तृसुता साधो भविष्यति न संशयः कन्यका तादृशं वाक्यं श्रुत्वा गगनमण्डलात् क्षिप्रं तथा गृहं गत्वा प्रसादं च बुभुज सा तत्पश्चात् पुनरागत्य ददर्श स्वजनं प्रतिं ततः कलावती कन्या जगाद पितरं प्रति इदानीं च गृहं याहि विलम्बं कुरुषे कथम् तच्छ्रुत्वा कन्यका वाक्यं सन्तुष्टो भूद्वणिक्सुतः पूजनं सत्यदेवस्य कृत्वा विधिविधानतः धनैर्बन्धुर्गणैर्युक्तं सार्धं जगाम निजमन्दिरं पौर्णमास्यां च सङ्क्रान्तौ कृतवान् सत्यस्य पूजनम् इहलोके सुखं भुक्त्वा चान्ते सत्यपुरं जयौ बोलिए श्रीमन वृंदा विहारी लाल की जय हो सत्यनारायण भगवान की जय हो। चौथा अध्याय संपूर्ण। पंचमो अध्यायः सूत उवाच यथान्यत् संप्रवक्ष्यामि शृणुध्वं मुनिषत्तमा यासीत तुंगध्वजो राजा प्रजापालन तत्परः प्रसादं सत्यदेवस्य त्यक्त्वा दुःखमवापसः एकदा स वनं गत्वा बहुविधान् हत्वा बहुविधान् पशून् आगत्य वटमूलं च दृष्ट्वा सत्यस्य पूजनं गोपाः कुर्वन्ति सन्तुष्टाः भक्तियुक्ता स बान्धवा राजा दृष्ट्वा तु दर्पेण न गत्वा न नमामसः ततो गोपगणाः सर्वे प्रसादं निरिपसन्निधौ संस्थाप्य पुनरागत्य भुक्त्वा सर्वे यथेप्सितं ततः प्रसादं सन्तज्य राजा दुःखमवापसः
तस्य पुत्र शतं नष्टं धनधान्यादिकं च यत् सत्यदेवेन तत्सर्वं नाशितं मम निश्चितम् अस्तस्तत्रैव गच्छामि यत्र देवस्य पूजनं मनसा तु विनिश्चस्त्य गोपालसन्निधौ ततोऽसौ सत्यदेवस्य पूजां गोपगणैः सह भक्तिसद्भान्वितो भूत्वा चकार विधिना नृपः सत्यदेव प्रसादेन धनपूतान्वितो भवति इह लोके सुखं भुक्त्वा चान्ते सत्यपुरं जरौ य इदं कुरुते सत्यं व्रतं परमदुर्लभं शृणोति च कथां पुण्यां भक्तियुक्तः फलप्रदां धनधान्यादिकं तस्य भवेत् सत्यप्रसादतः दरिद्रो लभते वित्तं बद्धो मुचेत बन्धनात् भीतो भयात् प्रमुचेत सत्यमेव न संशयः ईप्सितं च फलं भुक्त्वा चान्ते सत्यपुरं व्रजेत् इति वा कथितं विप्राः सत्यनारायणव्रतं यत्कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः विशेषतः कलियुगे सत्यपूजा फलप्रदा केचित् कालं वदिष्यन्ति सत्यमीशं त्वमेव हि सत्यनारायणं केचित् सत्यदेवं तथा परे स नानारूपधरो भूत्वा सर्वेषामीप्सितप्रदः भविष्यति कलौ सत्यरूपी सनातनः श्रीविष्णुना धृतं रूपं सर्वेषामीप्सितप्रदम् य इदं पठते नित्यं शृणोति मुनिसत्तमाः तस्य नश्यन्ति पापानि सत्यदेव प्रसादतः प्रथम कैस्तु कृतं पूर्वं सत्यनारायण तेषां त्वमानि कथयामि मुनीश्वरा सतानन्दो महाप्राज्ञः सुदामा ब्राह्मणो यभूत् तस्मिन् जन्मनि श्रीकृष्णं ध्यात्वा मोक्षमवापः काष्ठभार बहुभिल्लो गुहराजो बभूवः तस्मिन् जन्मनि श्रीरामं सेव्यं मोक्षं जगाम वै उल्कामुखो महाराजो नृपो दशरथो भवत् श्रीरङ्गनाथं सम्पूज्यं श्रीवैकुण्ठं तदागमत् धार्मिकः सत्यसन्धश्च साधु मोरध्वजो भवेत् चेहार्धचक्रकचा छित्त्वा दत्त्वा मोक्षमवापः तुंगध्वजो महाराजः स्वायंभूरभवत् किल सर्वान् महागवतान् श्रुत्वा श्रीवैकुण्ठं तदागमत् भूत्वा गोपाश्च ते सर्वे ब्रजमण्डलवासिनः निहत्य राक्षसान् सर्वान् गोलोकं तु तदा ययुः। बोलिए श्रीमन् वृंदा विहारी लाल की जय, सत्यनारायण भगवान की जय। चलिए अब उसको बंद कर दीजिए।